यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येते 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 पश्यन्ति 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 यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः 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 लोभो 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 पहतचेतसः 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 लोभोपहतचेतसः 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 यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं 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 दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे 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 पातकं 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 मित्रद्रोहे च पातकं मित्रद्रोहे च पातकं मित्रद्रोहे च पातकं कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्।